सर्वेभ्यो नमो नमः। अहमस्मि विजयलक्ष्मी साहू। अहं नेतृत्वस्य महत्त्वं विषये किञ्चित् वच्मि। नेतृत्व इत्यस्य आङ्ग्लभाषायां लीडर्शिप् इति उच्यते। नेतृत्वं मानवजीवनस्य समाजव्यवस्थायाः च अत्यन्तं महत्त्वपूर्णं तत्त्वं वर्तते। समाजे विविधकर्माणि जनाः कुर्वन्ति। सर्वे च समानलक्ष्यप्राप्तये प्रयत्नशीलाः भवन्ति। एतेषां प्रयत्नानां समुचितसञ्चालनाय मार्गदर्शनाय च नेतृत्वस्य आवश्यकता भवति। नेतृत्वस्य अर्थः केवलम् अधिकारप्रयोगः न, अपि तु कर्तव्यबोधनाय प्रेरणा, अनुशासनं, मूल्यानां संरक्षणं च अस्ति। सः नेताः उच्यते यः स्वकीय आचरणम् आदर्शरूपेण प्रदर्शयति, यः जनानां विश्वासं सम्पादयितुं समर्थः भवति, तथा यः अन्यान् उत्तमकर्माणि कर्तुं प्रेरयन्ति, तथा समाजस्य, संस्थायाः, राष्ट्रस्य हितमेव चिन्तयन्ति, सः उत्तमनेतारः भवन्ति। पुनश्च प्राचीनभारतपरम्परायां नेतृत्वस्य महत्त्वं विषये प्रतिपादितं भवति। वेदेषु, उपनिषत्सु, रामायणे, महाभारते, नीतिशास्त्रेषु च उत्तमगुणानां वर्णनाः सन्ति। तथा राजा स्वधर्म आचरयन्ति इति सिद्धान्तः दर्शयति यत् नेताः धर्मनिष्ठः, स्वधर्मपालनाय तथा न्यायप्रियः, करुणामयः च भवेत्। भगवान् श्रीरामः, महाराजा युधिष्ठिरः, पुनश्च छत्रपति शिवाजिः एतेषां महापुरुषाः आदर्शनेतृत्वस्य उदाहरणं सन्ति। पुनश्च सर्वेषु क्षेत्रेषु नेतृत्वस्य स्थानं महत्त्वपूर्णम् अस्ति। नेतृत्वस्य अभावे कार्येषु स्वच्छता न दृश्यते। जनाः स्वेच्छया स्वलाभाय एव कार्यं कुर्वन्ति। अतः योग्यनेतृत्वस्य आवश्यकता समाजे महत्त्वपूर्णम् अस्ति। आधुनिककाले नेतृत्वस्य स्वरूपम् अधिकं व्यापकं जातम्। तस्मिन् क्षेत्रे जनाः स्वयमेव नेतृत्वं निर्वाचयन्ति, यथा लोकतन्त्रे अपि। लोकतन्त्रे जनाः स्वनेतारः निर्वाचनं कुर्वन्ति। पुनश्च ततः जनानाम् अपि कर्तव्यं भवति यत् ते सुयोग्यान्, स्वचरित्रवान् नेतृत्वं चयनं कुर्वन्तु। केवलं भाषणकौशलस्य लोकप्रियता पर्याप्ता न, अपि तु नेतुः चरित्रं, कार्यक्षमता, सामाजिक दायित्ववान् च मूल्याङ्कनस्य आधारः भवेत्। अन्ततः वक्तुं शक्यते यत् नेतृत्वं समाजस्य प्राणः इव सन्ति। तथा यदा शरीरं प्राणविना न तिष्ठति, तथैव उत्तमसमाजः उत्तमनेतृत्वस्य विना न तिष्ठन्ति। पुनश्च समाजः योग्यनेतृत्वं विना उन्नतिः कर्तुं न शक्यते। सौम्य, दृढ, करुणामय, दूरदर्शी च नेतृत्वः एव स्वस्थसमाजस्य, स्वस्थराष्ट्रस्य च आधारः भवति। अतः उत्तमनेतृत्वस्य महत्त्वम् अस्माकं समाजे बहुधा वर्तते। यथा पुरातनकाले नेताः स्वधर्मवान् भवन्ति, तथैव अधुना एव साम्प्रति समाजे नेतारः स्वकर्तव्यनिष्ठः, धर्मपरायणाः भवेत् इति। अतः सामाजिकजीवने अपि पुनश्च स्वजीवने अपि, यथा परिवारे उत्तमव्यक्तित्वस्य, उत्तमनेतृत्वस्य गठनं भवति, एक उत्तमपरिवारः भवेत्, तथैव उत्तमनेतारः यदा भवन्ति समाजे, तथैव उत्तमराष्ट्रस्य निर्माणम् अपि कर्तुं शक्यते। अतः एवं वक्तुं शक्यते यत् उत्तमराष्ट्रस्य निर्माणे नेतारः उत्तमनेतृत्वस्य महत्त्वपूर्णं स्थानं वर्तते। नेतृत्वस्य महत्त्वं सर्वकालं सर्वक्षेत्रेषु
च अनिवार्यम् अस्ति इति। धन्यवादः। नमो नमः।